एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रवाचकः ध्रुव भट्टराई। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः ह्यः सत्ता सहकारिण नेपाली कांग्रेस दलस्य सभापतिना शेरबहादुर देउवा भिदेन प्रमुख प्रतिपक्षिणः नेकपा एमाले दलस्य अध्यक्षेण केपी शर्मा ओलीना च सह प्रधानमन्त्री निवासे विस्तृत शान्ति संविधाय विविध पक्षेषु व्यमृशत् एतस्याः संविधाय अन्तर्गतानाम् अवशिष्ट क्रियान्वयनानां विषयाणां यथाशक्यं शीघ्रं निर्णयस्य विषये नेतृत्रयस्य मध्ये विमृष्टमिति प्रधानमन्त्रिणा नैज सचिवालयो ज्ञापयति। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्ड भाषते देशस्य अर्थतन्त्रं प्रभावितं सदपि संकटे नास्ति शनै सुधारोन्मुखं च वर्तते। सिंहप्रासादवर्तिनी प्रधानमन्त्री कार्यालय ह्यो नेपालस्य आर्थिक पक्षस्य विषये नैज क्षेत्रस्य प्रतिनिधिभिः सहित विमर्शने प्रधानमन्त्री प्रचण्ड अकथयत् अर्थतन्त्रं चलनशीलं विधातुं सर्वकार नैज क्षेत्रेण सहैव वर्तते। प्रधानमन्त्री प्रचण्ड अवदत् सर्वेषां संयुक्त प्रयासादेव अर्थतन्त्रं गतिशीलं विधातुं शक्यते इत्यतः अर्थतन्त्रस्य सुधाराय मेलनेन कार्यं कर्तुं सर्वेषां सहयोग सहकार्य आवश्यकता वर्तते। यो विहितेन विमर्शनेन तादृशं वातावरणं निर्मितमस्ति। प्रधानमन्त्री प्रचण्ड अब्रवीत् कोषागाराणां वित्तीय संस्थानां च वर्धमानानां वृद्धि धनाङ्कानां नियन्त्रणाय सहकारी क्षेत्रस्य समस्यानां समाधानाय च पृथक् संयन्त्रं निर्माय अग्रे वर्धितुं सर्वकारः क्रियाशीलो वर्तते। विमर्शनानन्तरम् उपवेशनं सम्बोधयन् प्रधानमन्त्री प्रचण्डः आर्थिक क्षेत्रस्य सुधाराय सर्वकारेण धनसञ्चयगतं व्ययं वर्धयितुं विपुलानां पूर्वाधार योजनानां यथासमयं कार्यसम्पादनाय विशेषां अग्रेसरतां दर्शयितुं च बलं प्रादात्। विमर्शने नैज क्षेत्रस्य प्रतिनिधयः सर्वकारीय सेवा प्रवास सारल्येन शीघ्रं सम्पादनस्य एतदर्थं दीर्घकालिकीम् आर्थिक नीतिम् अवलम्ब्य सर्वकारस्य अग्रे प्रवर्धनस्य च आवश्यकतां प्रादर्शयन् इति नेपाल चेम्बर अफ कमर्स संस्थाय अध्यक्ष राजेन्द्र मल्लः अज्ञापयत्। गत दिवसे उपवेशे नैज क्षेत्रस्य प्रतिनिधिभिः सह मन्त्रिण राजनीतिक दलानां नेतारश्च सहभागिनः आसन्। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्ड निगदति कोप 28 नामधेय जलवायु परिवर्तन सम्बद्धे अन्तर्राष्ट्रिय सम्मेलने नेपालः याचनाय वैपरीत्येन सशक्त रूपेण प्रस्तुतो भविष्यति। काष्ठमण्डपे गतदिने आयोजिते राष्ट्रिय जलवायु सम्मेलने प्रधानमन्त्री प्रचण्डः दुवै स्थाने आयोक्ष्यमाणे कोप 28 सम्मेलने पर्वतीय राष्ट्राणां समस्यानां रणनीतिक रूपेण पुरस्करणत्वेन वित्तानुदानं जलवायु न्यायस्य रूपेण प्राप्तुम् आत्मना पक्षपोषणं प्रमाण प्रस्तुतिश्च विधास्यते इत्यभाषत। प्रधानमन्त्री प्रचण्ड अकथयत् जलवायु परिवर्तने विद्यमानं निवेशनम् आधिक्येन ऋण केन्द्रितमस्तीति हेतोः एतत् परिवर्तनीयम्। प्रधानमन्त्री प्रचण्ड नेपालेन जलवायु वित्तस्य उपागमाय संयमानाय समस्या प्रक्रियागत काठिन्यस्य कोषस्य आवंटने दृष्टाय असमानताश्च विषयो सम्बद्ध निकायः विमृक्षति इति प्रत्यपादयत्। प्रधानमन्त्री प्रचण्ड जलवायु परिवर्तनस्य समाह्वानाम् अवसराणां च सम्बन्धी विश्व समुदायेन सह नेपालेन निरन्तरं संवाद विद्यमानस्थिति हेतोः एतस्य इतोपि परिणामदायकस्य अवसरस्य रूपेण कोप 28 सम्मेलनम् अस्तीति अवोचत्। संयुक्त राष्ट्र संघीय संरचना महासन्धि पक्ष राष्ट्राणां कोप 28 नामधेयम् 28 सम्मेलनम् अस्यैव नोभेम्बर मासस्य 30 दिवसात् डिसेम्बर मासस्य 12 दिवसं यावत् दुवै स्थाने आयोक्ष्यमाणं वर्तते। सम्मेलने प्रधानमन्त्रिणा प्रचण्डस्य नेतृत्वस्य नेपाली प्रतिनिधिमण्डलं सहभागी भविष्यति। न्याय परिषद उपवेशन सर्वोच्च न्यायालय रिक्त न्यायाधीश पदानां कृते षण्णां जनानां नामानि परामृष्टानि सन्ति। प्रधान न्यायाधीशस्य विश्वम्भर प्रसाद श्रेष्ठस्य अध्यक्षतायां ह्यः उपविष्टेन न्याय परिषद उपवेशेन उच्च न्यायालयानां न्यायाधीशानां सारंगा सुवेदी, अब्दुल अजीज मुसलमान, महेश शर्मा पौडेल, टेक प्रसाद ढुङ्गाना चित जनानां नामानि परामृष्टुं निर्णीतमस्ति। एवमेव विधि व्यवसायिनां पक्षतः वरिष्ठाधिवक्तृद्वयस्य सुनील कुमार पोखरेलस्य बालकृष्ण ढकालस्य च नामनि अपि परामृष्टे इति न्याय परिषदः प्रवक्ता मानबहादुर कार्की असूचयत्। एवमेव उपवेशन उच्च न्यायालयानां मुख्य न्यायाधीश पदानां कृते अपि जनानां नामानि परामृष्टानि सन्ति। सुर्खेतवर्तिन उच्च न्यायालयस्य मुख्य न्यायाधीश पदाय लोहित चन्द्र शाहस्य, पोखरावर्तिन उच्च न्यायालयस्य मुख्य न्यायाधीश पदाय माधव प्रसाद पोखरेलस्य, विराटनगरस्थस्य उच्च न्यायालयस्य मुख्य न्यायाधीश पदाय रमेश प्रसाद भण्डारिणश्च
नामानि परामृष्टानि वर्तन्ते एवमेव जनकपुरवर्तिन उच्च न्यायालयस्य मुख्य न्यायाधीश पदाय श्रीकान्त पौडेलस्य तुलसीपुरस्य उच्च न्यायालयस्य मुख्य न्यायाधीश पदाय नित्यानन्द पाण्डे विधस्य दीपायलवर्तिन उच्च न्यायालयस्य मुख्य न्यायाधीश पदाय शान्ति सिंह थापा विधायश्च नामानि परामृष्टानि वर्तन्ते इति प्रवक्ता कार्की अवोधयत्। सर्वोच्च न्यायालयेन टिकटक सामाजिक सञ्जालस्य सञ्चालनाय विहितस्य प्रतिबन्धनस्य कारणस्य विषये सर्वकारात् लिखितम् उत्तरम् अभियाचितं वर्तते। न्यायाधीशस्य विनोद शर्मण एकल न्यायपीठेन टिकटक सञ्जाल सञ्चालनाय विहितस्य प्रतिबन्धनस्य निर्णयस्य विरुद्धे पञ्जीकारितस्य आदेशाभियाचन निवेदनस्य उपरि ह्यः प्रारम्भिकं श्रवणं विधाय 10 दिनानाम् अभ्यन्तरे लिखितम् उत्तरम् अभियाच्य कारण प्रदर्शनादेश प्रदत्तोऽस्ति। सर्वोच्च न्यायालयस्य सहप्रवक्तु गोविन्द घिमिरे विधस्य अनुसारेण विवादेस्मिन् अस्यैव मार्गशीर्ष मासस्य 15 दिवसस्य अभ्यन्तरे लिखितम् उत्तरम् अभियाच्य मार्गशीर्ष मासस्यैव 29 दिवसाय श्रवणस्य दिनं निर्धारयितुम् आदेशः प्रदत्तोऽस्ति। सर्वकारेण गत कार्तिक मासस्य 27 दिवसे सामाजिक सद्भावे प्रभाव सर्जिता इत्युक्ता टिकटक सामाजिक सञ्जालस्य सञ्चालनाय विहितस्य प्रतिबन्धनस्य निर्णयस्य विरुद्धे वरिष्ठाधिवक्ता दिनेश त्रिपाठिन सहितै 10 जनै पृथक पृथक निवेदनानि पञ्जीकारितानि आसन्। संचार सूचना प्रविधि मन्त्रालयेन असुरक्षितं सञ्जालं न प्रयुक्तम् अनुरुद्धं वर्तते। सर्वकारेण टिकटक सामाजिक सञ्जाल पिधापित सन्नपि फ्री VPN ओपन DNS प्रविध्यो प्रयोगेण व्यक्तिगत तथ्याङ्कानां चौर्यस्य अनुचित याचन व्यवहारस्य संकटवर्धनस्य च सम्भावना हेतुः तादृशं सञ्जालं न प्रयुक्तम् अनुरुद्धम् इति मन्त्रालयस्य सहसचिवेन प्रवक्त्रा च नेत्रप्रसाद सुवेदिन ह्यः प्रकाशितं विज्ञप्तौ उल्लिखितं वर्तते। एवमेव नेपाल प्रहरण साइबर ब्यूरो नाम्ना सुसंख्याभिलेखन निकायेन च विज्ञप्तिं प्रकाश्य VPN सदृशेभ्य अवैध माध्यमेभ्य टिकटक सञ्जालं न प्रयुक्तम् अनुरुद्धं वर्तते। अनेन निकायेन अवैध माध्यमेन टिकटक सञ्जालस्य प्रयोगेण प्रयुक्तु महत्वपूर्णानां तथ्याङ्कानां व्यक्तिगतानां कोषागारीणां च विवरणां च संसूचनं प्राप्य आर्थिक दुरुपयोगस्य सुसंख्य सञ्जाल सुरक्षाश्च घटना वर्धमाना सन्ति इति विज्ञप्तौ उल्लिखितं वर्तते। विज्ञप्तौ अवैध सामग्रीणां संस्थापनेन चरित्र हत्याया सार्वजनिक नैतिकताया जातीय भाषिक धार्मिक सद्भावस्य विशृङ्खलनस्य च गतिविधयः टिकटक सञ्जाले प्राप्ता सन्ति इति हेतोः प्रविधे दुरुपयोगं न कर्तुं कारयितुं च अनुरुद्धं वर्तते। ललितपुर जनपद प्रशासन कार्यालयेन पुलचोक स्थितौ संयुक्त राष्ट्र संघीय कार्यालय मन्त्री निवासं च परितः पञ्चभ्य जनेभ्य अधिकानां व्यक्तीनां गमनागमनस्य निषेधनत्वेन आदेशः प्रदत्तो वर्तते। ललितपुर प्रमुख जनपदाधिकारिणा रुद्रप्रसाद पण्डितेन ह्यः प्रदत्ते आदेशे संयुक्त राष्ट्र संघीय कार्यालय मन्त्री निवासं च परितः सुरक्षाया संवेदनशीलतां दृष्टिगतां विधाय ह्यस्तन दिवसात् आगामिन षण्मासं यावत् क्रियान्वयनेन क्षेत्रेऽस्मिन् निषेधाज्ञा क्रियान्विता वर्तते। आदेशे स्थानीय प्रशासनाधिनियमस्य अनुसारेण आगामिनां षण्णां मासानां कृते पञ्चभ्य जनेभ्य अधिकाः व्यक्तयः एकीभूय जनप्रदर्शनं जनपरिवेष्टनम् अनशनं चेति सभान्दोलन सदृशान् विरोधस्य कार्यक्रमं न कर्तुं कारयितुं च निषेधः विहितोऽस्ति उल्लिखितं वर्तते। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः राष्ट्रस्य शिक्षा प्रणाल्यां संरचनायां पाठ्यक्रमेषु कार्यशैल्यां च गुणात्मक परिवर्तनस्य आवश्यकतां दर्शयति। नेपाल पुस्तक शिक्षण सामग्री विक्रय व्यवसायी महासंघेन करेन्ट मीडिया एण्ड रिसर्च सेन्टर प्रालि संस्थया च संयुक्तरूपेण ह्यस्तन दिवसात् राजधान्याम् आयोजिताम् एतत् ख्रीष्टवर्षीयां दक्षिणैशयिक राष्ट्रिय पुस्तक प्रदर्शनी उद्घाटनं असौ एवं अवोचत् इति समाचारः।